Om
ॐ गणपते नमः। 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 శ్రీ గణేశ సహస్రనామ స్తోత్రం. ఓం గణేశ్వరో గణక్రీడో గణనాథో గణాధిపః ఏకదంతో వక్రతుండో గజవక్త్రో మహోదరః లంబోదరో ధూమ్రవర్ణో వికటో విఘ్ననాయకః సుముఖో దుర్ముఖో బుద్ధో విఘ్నరాజో గజాననః భీమః ప్రమోద ఆనందో సురానందో మదోత్కటః హేరంబశంబరశంభుః లంబకర్ణో మహాబలః నందనాలంపటో భీమః మేఘనాథో గణంజయః వినాయకో విరూపాక్షో ధీరశూరో వరప్రదః महागणपतिर्बुद्धिप्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो अघनाशनः कुमारगुरु ईशानपुत्रो मूषकवाहनः सिद्धिप्रदः सिद्धिपतिः सिद्धिः सिद्धिविनायकः विघ्नोत्तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रः सकलः संमितामितः कूष्माण्डगणसम्भूतः दुर्जयो धूर्जयो जयः भूपतिर्भुवनेशश्च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखः विश्वरूपो निधिर्घृणः कविं कवीनां वृषभो ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिः निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थो सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलोपूषदन्तभित् उमाङ्गकेळिकुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदृश्यश्रीः पादाहत्याजितक्षितः सद्यो जातः स्वर्णभुजः मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रहसनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चिन्त्राकस्यामदशनो फालचन्द्रश्चतुर्भुजः योगाधिपोतारकस्थो पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिध्वजी देवदेवस्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपघ्नः शम्भुहास्यभूः शम्भुतेजस्शिवाशोकहारी गौरीसुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्षशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्ना ककुप्श्रुतिः ब्रह्माण्डकुम्भचिद्व्योमफालः सत्यशिरोरुहः जगज्जन्मलयोन्मेषनिमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रैकरथो धर्मः धर्मिष्ठो नाम बृंहितः ग्रहर्क्षदशनो वाणी जिह्वो वासवनासिकः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः
नदीनदभुजः सर्पाङ्गुलिकोतारकानखः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभः श्रीहृदयो मेरो पृष्ठोर्णवोदरः कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलोरुदग्रजानुकः पातालजङ्घो मुनिपत्कालाङ्गुष्ठत्रयीतनुः ज्योतिर्मण्डललाङ्गूलः हृदयालाननिश्चलः हृत्पद्मकर्णिकाशायी वियत्केलिसरोरुहः सद्भक्तध्याननिगणो पूजावारिनिवारितः प्रतापी काश्यपसुतः गणपो विटपीबली यशस्वी धार्मिकस्वोजाः प्रमथः प्रमथेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्रशिरोधृतपतः ज्वालिनेमौलिलालितः नन्दानन्दितपीठश्रीः भोगदाभूषितासनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नः सत्या नित्यवतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः लिपिपद्मासनाधारो वह्निधामत्रयालयः उन्नतप्रपदो गूढगुल्फः संवृतपार्षिकः पीनजङ्घश्लिष्टजानुः स्थूलो रूप्रोन्नमत्कटिः निम्ननाभिः स्थूलकुक्षिः पीनवक्षाः बृहद्भुजः पीनस्कन्धो कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गदक्षदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तम्भकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटको सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः श्वेतः श्वेताम्बरधरो श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणभूषाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः सर्वदैककरशाङ्गी बीजापूरगदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशे धृतोत्पलशाली मञ्जरे भृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधूतारिसमूहकः मातुलुङ्गधरो चूतकलिकाभृत्कुठारवान् पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः भारतीसुन्दरीनाथः विनायकरतिप्रियः महालक्ष्मीप्रियतमः सिद्धलक्ष्मीमनोहरः रमारमेशपूर्वाङ्गः दक्षिणो मामहेश्वरः महीवराहवामाङ्गरतिकन्दर्पपश्चिमः आमोदमोदजननस्वप्रमोदप्रमोदनः समेधितसमृद्धश्रीः बुद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रिः कृतवैमुख्यदुर्मुखः विघ्नसम्पल्लतोपघ्नः सदोन्निद्रमदद्रवः
विघ्नकृन्निघ्नचरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालनैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्तश्रीरधिष्ठितवसुन्धरः वसुधारा मनोमोदमहाशङ्खनिधिप्रभुः नमद्वसुमते मौळिमहापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः उग्रः प्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवान् ऐरावतादिसर्वाशावारणावरणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जयो जयपरिवारो विजयो विजयावहः अजितार्चितपादाब्जः नित्यानित्यावतंसितः विलासिनी कृतोल्लासश्चौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः सुभगा संश्रितपदः ललिता ललिताश्रयः कामिनी कामनः कामः मानिनी केळिलालितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागेश्वरेश्वरः नलिनी कामुको वामा रामा ज्येष्ठा मनोरमः रौद्री मुद्रितपादाब्जः कुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासः मदघूर्णितलोचनः उच्छिष्टगणेशो गणनायकः सार्वकालिकसंसिद्धिः नित्यशैव दिगम्बरः अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविलो प्रतिरथो अच्युतो अमृताक्षरः अप्रतर्क्ष्योक्षयो जय्यो अनाथश्च अनामयः अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः अनाकारोऽभिभूम्यग्निबलघ्नो व्यक्तलक्षणः आधारपीठ आधाराधेयवर्जितः आखुवाहनकेत्वाशापूरकाखुमहारणः इक्षुसागरमध्यस्थः इक्षुभक्षणलालसः इक्षुचापेतिरेकश्रीः इक्षुचापनिषेवितः इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्यामः इन्दुमण्डलनिर्मलः इन्द्रप्रिय इडाभाग इडाधाम्नेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौळिरीशान ईशानसुत ईशखः ईषणत्रयकल्पान्त ईहामात्रविवर्जितः उपेन्द्र उडुभृन्मौळिरुडेरकबलिप्रियः उन्नतानन उत्तुङ्ग उदरस्त्रिदशाग्रणीः ऊर्जस्वानुज्वलतनु ऊहोपोहदुरासदः ऋग्यजुस्सामसम्भूतबुद्धिसिद्धिप्रवर्तकः ऋजुचित्तैकसुलभः ऋणत्रयविमोचनः स्वभक्तविघ्ननाशश्च सुरद्विक्षक्तिलोपकृत् विमुखार्चाविलुप्तश्रीः लुता विस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः एजिताखिलदैत्यश्रीरेजिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्य ऐहिकामुष्मिकप्रदः ऐरम्मदसमोन्मेष ऐरावतनिभाननः।
ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः औदार्यनिधिरौद्धत्यधुर्य औन्नत्यविग्रहः सुरनागानामङ्कुशश्च सुरविद्विषामङ्कुशः असमस्तविसर्गान्तपादेषु परिकीर्तितः कमण्डलुधरः कल्पो कपर्दीकलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बकोरकाकारो कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथको कोटिसूत्रभृत् खर्वो खड्गप्रियो खड्गी खतान्तस्थः खनिर्मलः खर्वाटशृङ्गनिलयो खट्वाङ्गी खदुरासदः गणाढ्यो गहनो गम्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जः गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यः गुहागमनिरूपितः गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरोर्गुरुः घण्टाघर्घरिकामाली घण्टकुम्भो घटोदरः चण्डश्चण्डीश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपिता चिन्तामणिचर्वणलालसः छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यो छन्दविग्रहः जगद्योनिर्जगत्साक्षि जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः झलज्झलोल्लसद्दानझङ्कारि भ्रमराकुलः टङ्कारस्फारसंवारानुकारि मणिनूपुरः तापत्रयनिवारी च सर्वमन्त्रैकसिद्धिदः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौको ढुण्ढिविनायकः तत्त्वानां परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुस्थाणुप्रियस्थाता स्थावरो जङ्गमो जगत् दक्षयज्ञप्रमथनो दाता दानवमोहनः दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः दन्तप्रभिन्नाभ्रमलो दैत्यवारणदारणः दंष्ट्रालग्नद्विपघटो देवार्धं नृगजाकृतिः धनधान्यपतिर्धन्यो धनदो धरणीधरः ध्यानैकप्रकटो ध्येयः ध्यानो ध्यानपरायणः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कळो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदः परात्परः पशुपतिः पूर्णमोदकसारवान् पूर्णानन्दो परानन्दो पुराणपुरुषोत्तमः पद्मप्रसन्ननयनो प्रणताज्ञानमोचनः प्रमाणप्रत्ययातीतो प्रणतार्तिनिवारणः फलहस्तो फणिपतिः फेत्कारफणितप्रियः बाणार्चिताङ्घ्रियुगलो बाणकेळीकुतूहली ब्रह्मा ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावळिमेखलः भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः
मेखलावान्मन्दगतिः मतिमत्कमलेक्षणः महाबलो महावीरो महाप्राणमहामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्षो लक्षप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः लास्यप्रियो लास्यपदो लाभकृल्लोकविसृतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुः विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्री वज्रनिवारणः विश्वबन्धनविष्कम्भधारो विश्वामरप्रभुः शब्दब्रह्मशमप्राप्यो शम्भुशक्तिगणेश्वरः शास्ता शिखाग्रनिलयो शरण्यो शिखरीश्वरः षड्ऋतुकुसुमस्रग्वी षडाधारो षडक्षरः संसारवैद्यसर्वज्ञो सर्वभेषजभेषजः सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः सिन्दूरितमहाकुम्भः सदः सद्व्यक्तिदायकः साक्षी समुद्रमथनो स्वसंवेद्यः स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी हंसो हस्तिपिशाचीशो हवनो हव्यकव्यभुक् हव्यो हृतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः क्षेत्राधिपो क्षमा भर्ता क्षमा परपरायणः क्षिप्रक्षेमकरो क्षेमानन्दो क्षोणिसुरद्रुमः धर्मप्रदोऽर्थदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः अभिरूप्यकरो वीरः श्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषघ्नो पुत्रपौत्रदः मेधादो कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भः दुष्टचित्तप्रसादनः पराभिचारशमनः दुःखभञ्जनकारकः लवस्त्रुटिः कलाकाष्ठा निमेषो घटिमुहूर्तकः प्रहरश्च दिवानक्तः अहोरात्रो अहर्निशम् पक्षो मासायनो वर्षाः युगः कल्पो महालयः राशिस्तारातिथिर्योगः वारः करण अंशकः लग्नो होराकालचक्रो मेरुसप्तर्षयः ध्रुवः राहुर्मन्दः कविर्जीवः बुधो भौमस्य शीरविः कालसृष्टिस्थितिर्विश्वः स्थावरो जङ्गमो जगत् भूरापोऽग्निर्मरुद्व्योमा अहङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णुः शिवो रुद्ररीशशक्तिः सदाशिवः त्रिदशाः पितरः सिद्धा यक्षा रक्षाश्च किन्नराः साध्या विद्याधरा भूताः मनुष्याः पशवः खगाः समुद्राः सरिताः शैलाः भूतो भव्यो भवोद्भवः साङ्ख्योपाताञ्जलो योगः पुराणश्च श्रुतिस्मृतिः वेदाङ्गाश्च सदाचारः मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वो काव्यनाटकः वैखानसो भागवतो मानुषो पाञ्चरात्रकः शैवः पाशुपतः कालमुखो भैरवशासनः शाक्तो वैनायकः सौरो जैनगार्हकसंहितः सदसद्व्यक्तरव्यक्तः सचेतनरचेतनः
बन्धो मोक्षः सुखो भोगः योगः सत्य अणुर्महत् स्वस्ति हुं रूपषड्रूप खड्गभ्रूश्च स्वधामयः स्वाहा रूपः स्रौषड्रूपो वौषड्रूपो वषण्मयः ज्ञानविज्ञान आनन्दो बोधः संवित्समो यमः एको एकाक्षरो एकाक्षरपरायणः एकाग्रधीरेकवीरो एकानेकस्वरूपधृत् द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्विपरक्षकः द्वैमातुरद्विवदनो द्वन्द्वातीतः द्वयातिगः त्रिधामा श्रीकरो त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तः चतुरात्मा चतुर्मुखः चतुर्विधोपायकरो चतुर्विधफलप्रदः चतुराननसम्प्रीतः चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः चतुर्थी पूजनप्रीतो चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यो पञ्चकृत्यकृत् पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चताळः पञ्चकरो पञ्चप्रणवभाविकः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः षट्कोणपीठषट्चक्रधामा षड्ग्रन्थिभेदकः षडध्वध्वान्तविध्वंसी षडङ्गुळमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्कर्तदूरषट्कर्मनिरतः षड्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डितः सप्तस्वर्लोकमकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः सप्तछन्दोनिधिः सप्तहोताः सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः सप्तच्छदामोदमदः सप्तछन्दोमुखप्रियः अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणः अष्टाङ्गयोगफलभुक् अष्टपत्राम्बुजाननः अष्टशक्तिसमृद्धश्रीरष्टैश्वर्यप्रदायकः अष्टपीठोपपीठश्रीरष्टमातृसमावृतः अष्टभैरवसंसेव्यः अष्टवन्द्योऽष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः नवनागासनाध्यासी नवनिध्यनुशासिता नवद्वारघनाधारो नवधारनिकेतनः नरनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गनवशक्तिशिरोद्धृतः दशात्मको दशभुजो दशदिशक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशादिरुद्रैः संस्तुत एकादशाक्षरः द्वादशोद्दण्डदोर्दण्डः द्वादशाङ्कनिकेतनः त्रयोदशभिदाखिन्न विश्वे देवाधिदैवतः चतुर्दशेन्द्रप्रभवो चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्यः चतुर्दशजगत्प्रभुः सामपञ्चदशो पञ्चदशी शीतांशुनिर्मलः
षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः सप्तसप्तदशी सप्तदशः सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशौषधिस्रष्टा अष्टादशमुनिस्मृतः अष्टादशलिपिव्यष्टिसमिष्टिज्ञानकोविदः एकविंशः पुमान् एकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीशः चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलातनुः नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गणः पञ्चाशदक्षरश्रेणिः पञ्चाशद्रुद्रविग्रहः पञ्चाशद्विष्णुशक्तीशः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणिः त्रिषष्ट्यक्षरसंश्रयः चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्धयोगिनी बृन्दवन्दितः अष्टषष्टिमहातीर्थे क्षेत्रभैरवभावनः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दशतमखः शतपत्रायते क्षणः शतानीकः शतधृतिः शतधारवरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनामसंस्तुत्यः सहस्राक्षबलापहः फणमण्डलसाहस्रफणिराजकृतासनः दशसाहस्रपणभृत्फणिराजकृतासनः अष्टाशीतिसहस्रौघमहर्षिस्तोत्रयन्त्रितः महाकायो महात्मापि चण्डिलश्चेष्टदोरसः आधारोऽसौ वेदमयो हेरम्बस्कन्दपूर्वजः लक्षाधीशप्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतः चतुर्लक्षप्रकाशितः चतुरशीतिलक्षाणां जीवनां देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः कोटियज्ञप्रमथनः कोटियज्ञफलप्रदः शिवाभवाद्यष्टकोटिविनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तदेवतासेव्यः अनन्तशुभदायकः अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः इति श्रीगणेशसहस्रनामस्तोत्रम्।